ಶ್ರೀಗುರುಭ್ಯೋ ನಮಃ. ಗಜಾನನಂ ಭೂತಗಣಾದಿ ಸೇವಿತಂ ಕಪಿತ್ಥಜಂಬೂಫಲಸಾರಭಕ್ಷಕಂ ಉಮಾಸುತಂ ಶೋಕವಿನಾಶಕಾರಣಂ ನಮಾಮಿ ವಿಘ್ನೇಶ್ವರ ಪಾದಪಂಕಜಂ ಸದಾ ಶಿವಸಮಾರಂಭಾ ವ್ಯಾಸಶಂಕರ ಮಧ್ಯಮಾ ಅಸ್ಮದಾಚಾರ್ಯಪರ್ಯಂತಾ ವಂದೇ ಗುರುಪರಂಪರಾ. ನಮಸ್ಸರ್ವೇಭ್ಯಃ. ಅದ್ಯ ಅಹಂ ಪ್ರಹ್ಲಾದಭಕ್तेः ನೃಸಿಂಹಶಕ್तेಶ್ಚ ಹರಿಕಥಾಂ ವಕ್ತುम् ಅತ್ರ ಉಪಸ್ಥಿತಾ अस्मि. एकदा हिरण्यकशिपोः मने किं भवति स्म? आगच्छन्तु पश्यामः. पुण्डरीकाक्ष नारायण हरे भक्तरक्षण दीक्षा दक्ष ನಾರಾಯಣ ಗೋವಿಂದ ದುಷ್ಟ ದೂರ ಪರಮ ಪಾವನ ಪಾಹಿ ಮಾಂ ಇತಿ ಹಿರಣ್ಯಕಶಿಪೋಃ ಸುತಸ್ಯ ಪರಮಭಾಗವತೋತ್ತಮಸ್ಯ ಪ್ರಹ್ಲಾದರಾಜಸ್ಯ ಹರಿಕಥಾ ಸಂಕೀರ್ತನಂ ಭವತಿ ಸ್ಮ. ಇದಂ ದೃಷ್ಟ್ವಾ ಹಿರಣ್ಯಕಶಿಪುಃ ಅತೀವ ಕುಪಿತಃ ಜಾತಃ. ತಸ್ಮಾದೇವ ಸಹ ಕಿಂ ಕೃತವಾನ್ ಮಹೋದಯ? ಸಹ ಕಿಂ ಕೃತವಾನ್ ನಾಮ ಪ್ರಹ್ಲಾದಸ್ಯ ನಾನಾವಿಧೈಃ ದಂಡನಂ ಕರ್ತುಂ ತಸ್ಯ ಹನನಂ ಕರ್ತುಂ ಪ್ರಯತ್ನಂ ಕೃತವಾನ್. किन्तु तकुवे विमनकु రాముండొక్కడుండు వరకు పకతోడుగా భగవంతుడు మును చక్రధారి అయి చందనయుండగ పక్కతోడుగా భగవంతుడు చక్రధారి అయి చందనయుండగ తక్కువే మనకు రాముండుండగా మనకి తక్కువేలా. तस्मात् सः हरिः एव मम त्राता मम दाता च इति हरौ विश्वासेन सः सर्वान् अपि धृत्वा सजीवः एव आसीत् प्रह्लादराजः. तस्मात् परमभागवतस्य भयं कुतः? इदं दृष्ट्वा एकवारं हिरण्यकशिपुः किं कृतवान्? अरे प्रह्लाद, अरे प्रह्लाद, प्रह्लाद कुत्र अस्ति भो भवतः हरिः? ఎక్కడున్నాడయ్యా నీ హరి ఇది సహ పృష్టవాన్. కుత్ర అస్తి హరిః? తస్మాదేవ వదంతి యత్ వినాశకాలే విపరీత బుద్ధిః ఇతి. యదా హిరణ్యకశిపోః వినాశమాగతం తదైవ నను సహ పరమభాగవతస్య ప్రహ్లాదస్య పీడనం కర్తుం నిశ్చయం కృతవాన్. తదా ప్రహ్లాదస్య కిం ఉత్తరమితి జానంతి? కలడంబోధి కలండు గాలి కలడాకాశమున్ కుంభిని కలడు కలడు ఇందుగలడందులేడని సందేహము వలదు చక్రి సర్వోపగతుండు ఎందెన్
हिरण्यकशिपुः स्तम्भस्य भेदनं कृतवान्। लब्धबलविद्युल्लता केळि विहारलक्ष्मी नारसिंह केळि विहारलक्ष्मी नारसिंह फालनेत्रानलब्धबलविद्युल्लता केळि विहारलक्ष्मी नारसिंह केळि विहारलक्ष्मी नारसिंह दारुणोज्ज्वलधगद्धगितदंशानलविकारस्फुलिङ्गसङ्गकृतिकया वैरिदानवघोरवंशभस्मीकरणकारणप्रकटवेङ्कटनारसिंह श्रीमत्प्रह्लादवरद गोविन्द गोविन्द इति नृसिंहः प्रत्यक्षः जातवान्। इदं सर्वं दृष्ट्वा सः तु हिरण्यकशिपोः हननमेव कृतवान्। अत्र किं चमत्कारः इति पश्यामः। यदा हिरण्यकशिपुस्तपः कृत्वा ब्रह्मदेवं प्रार्थितवान् यत् मम मृत्युः खे न स्यात्, नाम नखे मे मृत्युः स्यात् इति सः एव प्रार्थितवान्। तस्मादेव नृसिंहः नखे तव मृत्युः भवति, मम नखे तव मृत्युः भवति इति आशीर्वचनं कृतवान्। एतस्मादेव नृसिंहनखे हिरण्यकशिपोः मृत्युः भवति। भवतु इदानीं तु भक्तवत्सलस्य हरेः अवमानं नाम न तस्य निन्दा, तस्य भक्तानां पीडनमेव तस्य अवमानं ननु। तस्मात् किं जातं नाम अतीव कुपितः सन् इतोपि उग्रताण्डवं करोति स्म नृसिंहः। तथा किं जातं नाम प्रह्लादः एव तस्य सान्त्वनं कृतवान्। तच्च कथं श्रीमत्पयोनिधिनिकेतन नरसिंह स्वामी श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोग मणिराजित पुण्यमूर्ते योगीश शाश्वत शरण्य भवान्विपोता लक्ष्मीन्द्र सिंह मम देहि करावलम्बम् इति प्रार्थनां कृतवान्। तथा नृसिंहः शान्तः भूतवान्। इदमेव श्रवणभक्त्या नवविधभक्तिषु श्रवणभक्त्या उद्धृतस्य प्रह्लादराजस्य कथा इति। इदानीं स्मरणभक्त्या वयमपि उद्धृता भवामः किम्? आगच्छन्तु एकवारं हरिनामस्मरणं कुर्मः। नामस्मरणादन्योपायं न हि पश्यामो भवतरणे राम हरे कृष्ण हरे तव नाम वदामि सदा नृहरे राम हरे नारसिंह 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 रक्ष मां। भवन्तः अपि नाम संकीर्तनं कुर्वन्तु। नारसिंह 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 रक्ष मां। नारसिंह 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 पाहि मां। नारसिंह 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 रक्ष मां। नारसिंह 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 पाहि मां। नारसिंह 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 रक्ष मां। नारसिंह रक्ष मां। प्रह्लादवरद गोविन्द गोविन्द। इदानीं मङ्गलाचरणेन हरेः पादयोः समर्पयामि।